समागम्य दृष्टुमभ्यागतो रणम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येषः तेजस्वी रश्मिभावनः येष देवासुरगणान् लोकान् पाति गभस्तिभिः येष ब्रह्मा च विष्णु च शिवस्कन्द प्रजापतिः महेन्द्रो धनदकालो यमः सोमोऽध्यपाम्पतिः पितरो वसवसाध्या यश्विनो मरुतो मनुः वायुर्वनी प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्य खगपूषा गभस्तिमान् सुवर्णसदृशोभानो हिरण्यरेता दिवाकरः अथ रविरवदनिरीक्ष्य रामम् मुदितमनाः परमं प्रहृष्ट्यमानः निशिचरपति समक्षं विदित्वा सुरगण मध्यगतो वचस्त्वरे